ஆழ்வார் எம்பெருமானார் ஜீயர் திருடிகளே சரணம், ஜீயர் திருடிகளே சரணம். ஸ்ரீவத்ஸ சின்னமிஸ்ரேபியः श्रीवत्ससिन्नमिश्रेभ्यः श्रीवत्ससिन्नमिश्रेभ्यः नम उक्तिमदीमहे नम उक्तिमदीमहे नम उक्तिमदीमहे यदुक्तयस्त्रयी कण्ठे यदुक्तयस्त्रयी कण्ठे यदुक्तयस्त्रयी कण्ठे यान्ति मङ्गलसूत्रताम् यान्ति मङ्गलसूत्रताम् स्वस्ति श्रीर्दिशदादशेषजगताम् स्वस्ति श्रीर्दिशदातशेषजगताम् स्वस्ति श्रीर्दिशदातशेषजगताम् गोपसर्गस्थितिः सर्गोपसर्गस्थितिः स्वर्गं दुर्गतिम् आपवर्गिकपदम् स्वर्गं दुर्गतिमापवर्गिकपदम् स्वर्गं दुर्गतिमापवर्गिकपदम् सर्वं च कुर्वन् हरिः सर्वं च कुर्वन् हरिः सर्वं च कुर्वन् हरिः यस्यावीक्ष्य मुखम् यस्यावेक्ष्य मुखम् तदिङ्गितपराधीनो तदिङ्गितपराधीनो विदत्ते किलम् क्रीडेयं खलु नान्यतास्य रसदा क्रीडेयं खलु नान्यदास्य रसदा स्यादैकरस्यादया हे श्रीर्देवी समस्तलोकजननीं हे श्रीदेवी समस्तलोकजननीं त्वां स्तोतुमीहामहे युक्तां भावय भारतीं प्रगुणय युक्तां भावय भारतीं प्रगुणय प्रेमप्रदानां दियं भक्तिं बन्धय नन्दयाश्रितमिमम् दासं जनं तावकम् लक्ष्यं लक्ष्मी कटाक्षवीचि विसृतेः देस्यामचामि वयम् स्तोत्रं नाम किमामनन्ति कवयो यद्यन्यदीयान् गुणान् अन्यत्र द्वसतोदिरूप्यपणितिः सा तर्हि वन्द्या त्वयि सम्यक् सत्यगुणाभिवर्णनमतो ब्रूयुः कथं तादृशी वाक्वाचस्पतिनापि शक्यरचना त्वत्सद्गुणार्णोनितौ ये वाचां मनसां च दुर्ग्रहदया ख्याता गुणास्तावकाः तानेव प्रति साम्बुजिह्वमुदिता हैमामिका
हैमामिका भारती हैमामिका भारती हास्यं तत्तु न मन्महे हास्यं दत्तु न मन्महे हास्यं दत्तु न मन्महे न हि चकोर्ये काकिलां चन्द्रिकाम् न हि चकोर्ये काकिलं चन्द्रिकां न हि चकोर्ये काकिलां चन्द्रिकां नालं पातुमिति प्रगृह्य रसनाम् नालं पादुमिति प्रगृह्य रसनां नालं पादुमिति प्रगृह्य रसनाम् आसीत सत्यां तृषी आसीत सत्यां तृषी आसीत सत्यां तृषी क्षोदीयानपि दुष्टबुद्धिरपि श्रुतीयानपि दुष्टबुद्धिरपि श्रुतीयानपि दुष्टबुद्धिरपि निस्नेहोऽप्य निहोपिते निस्नेहोऽप्य निहोपिते निस्नेहोऽप्य निहोपिते कीर्तिं देवी लिहन्नहम् कीर्तिं देवी लिहन्नहं कीर्तिं देवी लिहन्नहं न च बिभेम्यज्ञो न जिह्रेमि च न च पिबेमि यज्ञो न जिग्रेमि च न च पिबेमि यज्ञो न जिग्रेमि च दुष्येत् सा तु न तावता दुष्येत् सा तु न तावता दुष्येत् सा तु न तावता न हि शुना लीडापि भागीरथी न हि सुनालीडाभिबाहीरति न हि सुनालीडाभिबाहीरति दुष्येत् स्वापि न लज्जते न च बिभेति दुष्येत् स्वापि न लज्जते न च पिबेति दुष्येत् स्वापि न लज्जते न च पिबेति आर्तिस्तु शाम्येच्छुनः आर्तिस्तु साम्येच्छुनः आर्तिस्तु साम्येच्छुनः ऐश्वर्यं महदेव वाल्पमतवा ऐश्वर्यं महदेव वाल्पमदवा ऐश्वर्यं महदेव वाल्पमदवा दृश्येत पुंसां हि यत् दृश्येत पुंसां हि यत् दृश्येत पुंसां हि यत् तल्लक्ष्म्या समुदीक्षणात् तव यतः अल्लक्ष्म्या समुदीक्षणात् तव यतः अल्लक्ष्म्या समुदीक्षणात् तव यतः सार्वत्रिकं वर्तते सार्वत्रिकं वर्तते सार्वत्रिकं वर्तते तेनैतेन न विस्मयेमहि तेनैतेन न विस्मयेमहि तेनैतेन न विस्मयेमहि जगन्नाथोऽपि नारायणः जगन्नाथोऽपि नारायणः जगन्नाथोऽपि नारायणः धन्यं मन्यत ईक्षणात् तव यतः धन्यं मन्यत ईक्षणात् तव यतः धन्यं मन्यत ईक्षणात् तव यतः स्वात्मानमात्मेश्वरः स्वात्मानम् आत्मेश्वरः स्वात्मानम् आत्मेश्वरः ऐश्वर्यं यदशेषपुंसि यदिदम् ऐश्वर्यं यदशेषपुंसि यदिदम् ऐश्वर्यं यदशेषपुंसि यदिदम् सौन्दर्यलावण्ययोः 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 रूपं यच्च हि मङ्गलं किमपि यल् रूपं यच्च हि मङ्गलं किमपि यल् रूपं यच्च हि मङ्गलं किमपि यल् लोके सदित्युच्यते लोके सदित्युच्यते लोके सदित्युच्यते तत्सर्वं त्वदधीनमेव यदतः तत्सर्वं त्वदधीनमेव यततः तत्सर्वं त्वदधीनमेव यततः श्रीरित्यभेदेन वा श्रीरिद्यभेदेन वा श्रीरिद्यभेदेन वा यद्वा श्रीमदीदृशेन वचसा यद्वा श्रीमदीदीतृशेन वचसा यद्वा श्रीमदीदीतृशेन वचसा देवी प्रतामश्नुते देवी प्रतामश्नुते देवी प्रतामश्नुते देवी त्वन् महिमावतीर्ण हरिणा देवी द्वन्महिमावतीर्ण हरिणा देवी द्वन्महिमावतीर्ण हरिणा नापि त्वया ज्ञायते नाभिद्वया न्यायते नाभिद्वया न्यायते यद्यप्येव मतापि नैव युवयोः यद्यप्येव मतापि नैव युवयोः यद्यप्येव मतापि नैव युवयोः
सर्वज्ञता हीयते सर्वज्ञता हीयते सर्वज्ञता हीयते यन्नास्त्येव तदज्ञताम् अनुगुणाम् यन्नास्त्येव तदज्ञताम् अनुगुणाम् यन्नास्त्येव तदज्ञताम् अनुगुणाम् सर्वज्ञताया विदुः सर्वज्ञताया विदुः व्योमाम्बोजमिदन्तया किल विधन् व्योमाम्बोजमिदन्तया किल विधन् व्योमाम्बोजमिदन्तया किल विधन् भ्रान्तोऽयमित्युच्यते भ्रान्तोऽयमित्युच्यते लोके वनस्पति बृहस्पति लोके वनस्पति बृहस्पति तारतम्यम् यस्या प्रसाद परिणाममुदाहरन्ति सा भारती भगवती तु यदीयदासी तां देवदेवमहिषीं श्रियमाश्रयामः यस्याः कटाक्ष मृदुवीक्षण दीक्षणेन सत्यः समुल्लसित पल्लवमुल्ललास विश्वं विपर्यय समुत्तविपर्ययं प्राक् तां देवदेवमहिषीं श्रियमाश्रयामः यस्याः कटाक्षवीक्षा क्षणलक्षं लक्षिता महेशास्युः श्रीरङ्गराजमहिषी सा मामपि वीक्षतां लक्ष्मीः கோயில் KOYIL என்னும் ஆப்பை கூகுள் பிளே ஸ்டோரிலிருந்தோ ஆப்பிள் ஆப் ஸ்டோரிலிருந்தோ டவுன்லோட் செய்து இது போன்ற சம்பிரதாய விஷயங்களை கேட்டு மகிழலாம். எங்கள் வலைத்தளம் koil.org KOYIL.org